ओम श्री चिन्मय सद्गुरवे नमः। दक्षिणामूर्ति स्तोत्रम ध्यान श्लोकाः। मौन व्याख्या प्रकटित पर ब्रह्म तत्वं युवानम् वर्षिष्ठान्ते वसद ऋषिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीडे वटविटपि समीपे भूमिभागे निषण्णम् सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरणदुःखच्छेददक्षं नमामि। चित्रं वटतरोर्मूले वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्न संशयाः निधये सर्वविद्यानां भिषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। चिद्घनाय महेशाय वटमूलनिवासिने सच्चिदानन्दरूपाय दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। Now, Dakshinamurti Ashtakam. विश्वं दर्पणदृश्यमाननगरे तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोध समये स्वात्मानमेवाद्वयम् तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये। बीजस्यान्तरिवाङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुनः मायाकल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावीव वृजिं भयत्यपि महायोगी ह्यस्वेच्छया तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये. You know, I was very tensed that whether my student
will bless me by learning this typical tune. But really, I feel blessed. All of the students who attended, they performed those two slokas wonderfully. So I am having the courage to go forward. Third one. Yasyaiva sphuranam sadatmakam. Yasyaiva sphuranam sadatmakam. Asatkalparthakam bhasate. You please write it asatkalparthakam bhasate. Asat. Okay. Otherwise, the meaning will be totally different. That sat kalparthakam bhasate. It is asat kalparthakam bhasate. If I ever get a chance, I will take classes on Dakshinamurti Ashtakam. The whole Vedanta has been capsuled in this small stotram, hymns. Yasyaiva sphuranam sadatmakam asatkalparthakam bhasate sakshat tattvamasiti vedavachasa sakshat tattvamasiti vedavachasa yo bodhayatyasritan यो बोधयत्याश्रितान् यत् साक्षात्करणाद् भवेन्न पुनरा यत् साक्षात्करणाद् भवेन्न पुनरा वृत्तिर् वृत्तिर्भवाम्भो निधौ. Punaravritti is one word. For teaching sake, I am just splitting it. But when we will learn, we should not break it. Vrittir bhavam bho nidhau yas sakshat karanat bhavenna punaravrittir bhavam bho nidhau तस्मै श्री गुरुमूर्तये नमः इदम् तस्मै श्री गुरुमूर्तये नमः इदम् श्री दक्षिणामूर्तये श्री दक्षिणामूर्तये. Third one we will repeat thrice. Yasyaiva sphuranam sadatmakam asatkalparthakam bhasate sakshat tattvamasiti vedavachasa yo bodhayatyasritan यत् साक्षात्करणाद् भवेन्न पुनरावृत्तिर्भवाम्भो निधौ तस्मै श्री गुरुमूर्तये नमः इदम् श्री दक्षिणामूर्तये.
Just think, imagine, and in Shivaratri day or any other day when total calm and serenity, and you will start singing in this manner in front of your beloved deity. Think about the ambience. Can't Shiva sleep? Can Shiva be without blessing and gracing you? Again, Yasyaiva Sphuranam Sadatmakam Asatkalparthakam Bhasate Sakshat Tattvamasiti Vedavachasa Yo Bodhayatya Sritan Yat Sakshat Karanad Bhavenna Punaravrittir Bhavam Bho Nidhau Tasmai Shri Guru Murtaye Namaidam Shri Dakshinamurtaye. Anyone has any doubt regarding this? Sandhya ji, any doubt? Okay. So, the third time we will chant. Yasyaiva sphuranam sadatmakam asatkalparthakam bhasate साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रिता यत् साक्षात् करणाद् भवेन्न पुनरावृत्तिर्भवाम् भो निधौ तस्मै श्री गुरुमूर्तये नमः इदम् श्री दक्षिणामूर्तये. Fourth one. You have no idea how deep meaning imbibed this fourth one. Everyone, each and everything. Nana chidra ghatodara sthita maha Nana chidra ghatodara sthita maha Deepa prabhavaswaram Deepa prabhavaswaram Nana घटोदर स्थित महादीप प्रभाभास्वरम. Once again. नानाच्छिद्र घटोदर स्थित महादीप प्रभाभास्वरम ज्ञानं यस्य तु चक्षुरादिकरणद्वारा ज्ञानं यस्य तु चक्षुरादिकरणद्वारा ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते बहिस्पन्दते
नानाच्छिद्रघटोदरस्थितमहादीप प्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते जानामीति तमेव भान्तम् जानामीति तमेव भान्तम् अनुभात्येतत् समस्तं जगत् अनुभात्येतत् समस्तं जगत्. Any similar mantra is coming in your mind? न तत्र सूर्य भाति न चंद्र तारकम नेमा विद्युतो भांति कुतोयम अग्निः. The third one, त्वमेव भान्तम अनुभाति सर्वम तस्य भाषा सर्वमिदं विभाति. The same concept. नाना छिद्र घटोदर, घट की उदर में, in the belly of a pot, earthen pot, and there are many holes, and inside there is a lamp. So from each and every holes, the lights are coming. And then Tvameva Bhantam Anubhati Sarvam, the same concept. Okay, let's come to the chanting. नानाच्छिद्रघटोदरस्थितमहादीप प्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते जानामीति तमेव भान्तम् अनुभात्येतत् समस्तं जगत् तस्मै श्री गुरुमूर्तये नमः इदम् श्री दक्षिणामूर्तये. Once more we will chant. नानाच्छिद्रघटोदरस्थितमहादीप प्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते जानामीति तमेव भान्तम् अनुभात्येतत् समस्तं जगत् तस्मै श्री गुरुमूर्तये नमः इदम् श्री दक्षिणामूर्तये. Clear? Anyone has any doubt? So, which chand is this, Swamiji? sorry? Which chand? What is the name of the chand? Maybe Sardul Vikrita Chanda. Maybe. Shardul Vikrita Chanda. A lot of chandas are there, you know. Matta Mayuri Chanda is there. If I get ever chance, I will teach you. Whatever I have learned,
I want to give everything else to my students. I want to be empty. You just prepare your acceptance inside. I will give everything else to you. Now, fifth one. Deham pranamapin. It's a very deeper sloka. I can't chant. Just, I need a few seconds. Deham prana. You please chant from the first or third one what we chanted today. Then I will come down and I will teach you fifth one today itself. Please start chanting Ushamma. Yes. यस्यैव स्फुरणं सदात्मक Sadatmakam. Please write it in सदात्मकम् असत Asat. कल्प Asatana. Amma. Asat kalparthakam bhas. असत कल्पार्थकं भासते साक्षात्त्वमसि सिति वेदवचसा No. Tattvamasiti. E. तत्त्वमसीति वेदवचसा यो बोधान्तमत्याश्रितान् Oh, yo bodhayatyasritan. Yo बोधयत्याश्रितान् यः साक्षात्करणेत् भवेत् karanat करणात् भवेन्न पुनरावृत्ति भवाम भोनिधो तस्मै vrittir. Amma. Vrittir. वृत्तिर् वृत्तिर्मां No. Actually, punaravrittihi. ओ Then bhava ambhonidhav. अच्छा So after sandhi, it is punaravrittir. पुनरावृत्तिर् Bhavambhonidhav. ओ तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये. Good. Rimi. Jasaiv Nana chidra. नानार्चिद्र घटोदरस्थित महा दीप प्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादिकरणद्वारा Karanadwara. Tu करणद्वारा Dwara. I. Don't forget that. द्वारा हाँ. द्वारा वही संपन्दते Spandan. Rit spandan, you know? स्पंदन Vahi spandan. वही स्पन्दते So second line, please chant again. Jnanam. ज्ञानं यस्य तु चक्षुरादिकरणद्वारा वही स्पन्दते जानामीति Hey. जानामीति Janamiti. All are dirgha. यानामीति
Not ya, it is ja, ja. जानमीति तमेव भान्तम अनुभान्तेत Anubhatyetat. 5 बार बोल. Anubhatyetat. अनुभान्तेत Hey, अनुभान्तेत hey. Anubhatye. Anubhatyetat. अनुभातेत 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 Tetana. समस्तम Anubhatyetat. तेतत् Hmm. अनुभातेतत् अनुभातेतत् समस्तं जगत् तस्मै श्री गुरु मूर्तये नमः इदं श्री दक्षिणामूर्तये Good. Pratima Amma. Unmute yourself, please. Pratima Amma, please unmute yourself. There is a microphone sign. You please press on it. On the screen, you will find. नाना छिद्र घटोत्तर स्थित महादीप प्रभास्वरम Prabhabhaswaram. ज्ञानम Prabhabhaswaram. प्रभाभास्वरम ज्ञानम यस्य तु दक्षिणादिकरणं द्वारा बहिस्पन्दते जानामीति तमेव भान्तम् अनुभाति तत्मत्तं जगत् तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये Wonderful. Suchitra Amma. कौन सा स्वामी जी? Third one. यस्य यस्य यस्यैव स्फुरणं सदात्मक. No, Amma. Please, whenever you will sit for the class, sit with a pencil, please. Sadatmakam. Ma halanta, then split it. Asat kalparthakam. यस्यैव स्फुरणं सदात्मकम् असत् कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोध्यत्याश्रितान् यो बोधयत्याश्रितान्. यो बोधय त्याश्रितान्. Yes. त्याश्रितान्. यत् साक्षात् करणात् भवेन् पुनरावृत्तिर्भवम्भो निधौ तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये. Good. Wonderful. Gately ji. नानाच्छिद्रघटोदरस्थितं महादीपप्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादिकरणं द्वारा बहिस्पन्दते जानामीति तमेव भान्तम् अनुभात्येत समस्तं जगत् तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये. Wonderful, wonderful. Jai Sri Amma. third one. Yes. यस्यैव स्फुरणं सदात्मकम् असत्कल्पार्थकं भासते साक्षात् तत्त्वम् असीति. No. Tattvamasi is one word.
साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यत् साक्षात् करणात् भवेन पुनरावृत्तिर्भवाम्भो निधौ तस्मै श्री गुरु मूर्तये नमः इदं श्री दक्षिणामूर्तये. Wonderful. Rakshamma, can you chant? Yes, chant. कौन सा वाला करूं, थर्ड की फोर्थ? Anything you choose and chant. नाना छिद्र घटोदर स्थित महादीप प्रभा भास्वरम ज्ञानम यस्य तु चक्षुरादिकरण द्वारा बहिस्पन्दते जानामीति तमेव भान्तम् अनुभाते Tameva समस्तं bhantam. जगत् Tameva bhantam. तमेव भान्तम् नुभा No. Then Anubhat. anubhatyetat samastam. भान्तम् अनुभान्तम् अच्छा जानामीति तमेव भान्तम् अनुभाते तत्समस्तं जगत् तस्मै श्री गुरुमूर्तये नमः इदं श्री दक्षिणामूर्तये. Wonderful. Beautiful. Anshu Amma. यस्यैव स्फुरणं No. Anshu Amma, please unmute yourself. Please unmute yourself. Yes. यस्यैव स्फुरणं सदात्मकम् असत्कल्पार्थकं भासते साक्षात् तत्त्वमसीति No, वेदवचसा. Amma. Sakshat Tattvamasiti. E is there. साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यत् साक्षात् करणात् भवेन पुनरावृत्तिर्भवाम्भो निधौ तस्मै श्री गुरुमूर्तये नम इदं श्री दक्षिणामूर्तये. Wonderful. Sushmita Amma, will you chant? Sushmita Amma, please unmute yourself. There is a microphone sign. Yes, wonderful. Oh, again you are muted. Please unmute. Just press once. Yes. Okay. Yes. Okay. And video. I want to lip move. I want to see your lip movement. Swamiji, whenever I am doing video, it is going off. I am trying Okay. again. Okay. Then Ah. no need. No See, need. it has gone off again. Okay. You chant. Shall I read? Yes. Not read. Chant. Sorry. Yasaiva sfuranang sadatmakam No. kalparthakam No. bhasate No. sakshat. No. Asat kalparthakam bhasate in the first line. Sorry, it has become opposite now. Asat kalparthakam bhasate sakshat vachasa yo bodhayataya shritan yat sakshat karanad bhavenna punarabrittir bhabam bhonidhau tasmai shri gurumurtaye namo idang shri dakshinamurtaye nana Wonderful. chidra Bas, bhadrasthita Amma. mahadeepa. Amma, bas. One slow. So now the fifth one we will learn. Deha pranamapindriyanyapi chalam. Deham pranamapindriyanyapi chalam.
देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः बुद्धिं च शून्यं विदुः देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः. Once again. देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः. स्त्रीबालान्धजडोपमास्त्वहमिति. It's a one word, you can't break it. स्त्रीबालान्धजडोपमास्त्वहमिति. स्त्री बाल अंध जड़ उपमा तु अहम इति भ्रांता भृशंवादिनः. This is the sandhi. If you split it, no need at the time of chanting we have to chant in sandhi. स्त्रीबालान्धजडोपमास्त्वहमिति. स्त्रीबालान्धजडोपमास्त्वहमिति भ्रान्ता भृशंवादिनः. भ्रान्ता भृशंवादिनः. माया शक्ति विलास कल्पित. माया शक्ति विलास कल्पित महाव्यामोह संहारिणे. महाव्यामोह संहारिणे. तस्मै श्री गुरुमूर्तये नमः इदम्. श्री दक्षिणामूर्तये. देहं प्राणमपीन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदुः. स्त्रीबालान्धजडोपमास्त्वहमिति भ्रान्ता भृशंवादिनः. माया शक्ति विलास कल्पित महाव्यामोह संहारिणे. Clear? From first we will means of this fifth sloka we will chant again. Deham pranamapindriyaanyapi chalam buddhim cha shunyam viduhu. Stri balandhajadopamastvahamitti bhranta भृशंवादिनः. माया शक्ति विलास कल्पित महाव्यामोह संहारिणे. तस्मै श्री गुरुमूर्तये नमः इदम्. श्री दक्षिणामूर्तये. Clear? Anyone has any doubt
Good.